व्याख्या मुद्रां करसर सिजई पुस्तकं शंखचक्रे बिभ्रद् भिन्न स्फटिक रुचिरे पुंडरीके नषाण अम्लान श्री रमृत विशदैरंशुभि प्लावयन्माम् आविर्भूया दनग महिमा मानसे वागभीष कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इतियामुकपटले संबद्धा समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सर्वदया सज्जनाः एतस्य संस्कृत शौर्यम् इतियामुकपटलस्य संस्थापकः प्रबंधकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः यथा जानन्ति महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य तत्रापि द्वितीयान्निकस्य विचारः प्रचलति। तत्र पुंयोगादाख्यायाम् इति सूत्रं यद्वर्तते तस्य व्याख्यानं चलति। पूर्वदिने पुंयोगादाख्यायाम् इति सूत्रस्य काशिकारीत्या विचारः सञ्जातः। अनन्तरं तत्र गोपालकादीनां प्रतिषेधः इति विषये अत्र विचारोपि सञ्जातः। अद्य अग्रे तावत् विचारः भवति पुंयोगादाख्यायां तद्धित लुग् वचनं इति विषये इति वार्तिकम् अस्ति, तत्र विचारः चलति। तत्र भाष्यकारः एतद् वार्तिकं व्याचक्षाणः कथयति पुंयोगात् आख्यायां तद्धितस्य लुग् वक्तव्यः, अर्थात् पुंयोगादाख्यायां यत्र तद्धितं भवति तद्धित प्रत्ययः तस्य तद्धित प्रत्ययस्य लुक् कथनीयः। केन तद्धित प्रत्ययः भवति उच्यते तस्येदम् इति प्राप्नोति। तो तस्येदम् इति सूत्रेण अत्र यः तद्धित प्रत्ययः भवति तस्य तद्धित प्रत्ययस्य लुक् भवति इति कथनस्य आशयः। नहि तर्हि इदानीम् इदं भवति प्राष्ठ्याः इमा प्राचर्य इमा, अर्थात् पृष्ठशब्दात् यदा अत्र तत्र यदा प्राष्ठ इति शब्दात् पृष्ठ इति शब्दात् अणप्रत्ययः क्रियते, अनेन पुंयोगाद्याख्यायां गीष् क्रियते, तस्य तद्धित प्रत्ययस्य लुकि सति प्राष्ठ्याः इमाः इति न भवितुमर्हति। एवं प्रचर शब्दादपि तत्र तद्धित प्रत्यय कृते सति अत्रापि गीषि सति प्राचर्य इमाः इति रूपं न स्यात्। अत्र भाष्यकारः कथयति यत् तद्धित प्रत्ययस्य लुक् भवति किन्तु सः लुक् विभाषा वक्तव्यः, विकल्पने सः लुक् करणीयः। यदा लुक् भवति तदा पृष्ठी इत्येव रूपं भवति, यदा च लुक् न भवति तदा प्राष्ठी इति रूपं भवति। अर्थात् तद्धित लुकि सति अत्र तद्धित लुकि सति यथा तत्र उच्यते यः शिष्यते स लुप्यमानार्थाभिधायी इति नियमः वर्तते। तो यः प्रकृतिमात्रः अवशिष्यते सः प्रकृति स्वरूपः शब्दः तत्र प्रत्ययान्तस्य सम्पूर्णस्य यः अर्थः तम् अर्थं कथयति। यः शिष्यते स लुप्यमानार्थाभिधायी इति नियमस्य जागरूकत्वात्,
एवं रीत्या अत्र पृष्ठीति रूपमेव स्यात् लुक् सति प्राष्ठीति रूपं न स्यात्। एवमेव यदा लुक् न भवति तदा प्राष्ठीति रूपं स्यात् इति भाष्यकारः प्रतिपादितवान्। एतत् विषये अत्र तद्धित लुक् वचनम् इति प्रतीकमादाय अत्र कैयटः कथयत् तस्येदम् इति सम्बन्धस्य भेदनिबन्धनत्वात् भेदाश्रय तद्धितोत्पत्तौ सत्यां तस्य लुक् वक्तव्यः। लुक् च सति प्रकृतिरेव पृष्ठशब्दः तद्धितार्थं स्त्रियम् अविधत्ते। कथम् अविधत्ते? या शिष्यते स लुक्मानार्था विधायि इति नियमस्य तत्त्वात्। तेन पृष्ठी इति रूपमेव स्यात् प्राष्ठी इति रूपं न स्यात्। एतद् विषये भाष्यकारः कथयति यद्येवं नार्थः लुका विभाषा तद्धितोत्पत्ति यद्येवम् अर्हि तत्र अत्र लुकः का आवश्यकता? अत्र तद्धितोत्पत्ति एव वैकल्पिका भवति। यदा तद्धितोत्पत्ति तदा प्राष्ठी इति रूपं, यदा तद्धितोत्पत्तिर्न भवति तदा पृष्ठी इति रूपम्। अतः अत्र प्राष्ठी इति पृष्ठी इति रूपं लुकः विकल्पापेक्षया प्रत्ययविधानस्य वैकल्पिकत्वं स्वीक्रियते। तेनापि प्राष्ठी पृष्ठी इति रूपद्वयस्य सिद्धिः स्यात्। किमर्थम् अत्र लुक् इति प्रश्नः पुनापि उत्थितः। तद्विषये भाष्यकारः कथयति एवमपि लुग् वक्तव्यः। अत्र लुग् एव कथनीयः। कथं? नहि अन्तरेण तद्धितस्य लुकं परार्थे शब्दः वर्तते। तात्पर्यं किमस्ति? यः शब्दः वर्तते सः अर्थविशेषः कदा स्यात्? यदा प्रत्ययः स्यात्। यदा प्रत्ययः न भवति तर्हि स्वकीयं सामान्यमेव अर्थः विधत्ते शब्दः विशिष्टम् अर्थं नैव कथयति। अत्रापि चेत् पृष्ठशब्दात् पृष्ठस्य इदम् इति विग्रहे कुञ्योगादाख्याम् इत्यस्य रूपे पुरुषस्य सम्बन्धत्वात् तद् तद्धितः लुक् सत्यपि अत्र पृष्ठशब्दः तत् पृष्ठसम्बन्धि अर्थं कथयिष्यति। लुकि सत्यपि यः शिष्यते लुमर्थाभ्यायि इति नियमस्य सत्त्वात् चेत् तदा यदा लुग् न भवति तदापि तस्य तादृशप्रत्ययान्तात् तदर्थं कथयत्येव। अतः अर्थभेदः न भवति लुकि सति। यदा प्रत्ययविकल्पः क्रियते तर्हि अर्थभेदः स्यात्। प्रत्ययान्तस्य अर्थभिन्नः, प्रत्ययरहितस्य प्रकृतिमात्रस्य अर्थः अन्यः। एवं रूपेण अर्थभेदः भवति किन्तु प्रत्यये सति। अत एव अत्र एवमपि लुग् वक्तव्यः नहि अन्तरेण तद्धितस्य लुकं परार्थे शब्दो वर्तते। एवं रूपेण तद्धितस्य विकल्पेन उत्पत्तौ अपक्षे वाक्यमेव भवति पृष्ठस्य इदम् अत्र तद्धित तत्र विकल्पेन उत्पत्तौ तत्र च पृष्ठशब्दः पुंस्ये वर्ते न तु स्त्रियां स्यात्। तस्मात् स्त्रीवृत्तित्वं चेद् यदा भवान् वाञ्छति तर्हि अत्र तद्धितं पद्धित प्रत्ययमिदः तस्य लुक् एव कर्तनीयः। अत्र लुकः वैकल्पिकत्वम् आश्रयणीयं न तु प्रत्ययस्य वैकल्पिकम् आश्रयणीयम् इत्याशयः। अपि पुनस्तस्यामेव पृष्ठशब्दो वर्ते तर्हि यदा इत्थं स्वीक्रियते तत्रापि कश्चन एकः दोषः। कः दोषः? यदि प्रत्ययः सर्वदैव भवति, प्रत्ययस्य वैकल्पिकत्वं नैङ्गीक्रियते तर्हि पृष्ठशब्दः शब्दः सर्वत्रैव सर्वदैव तत्र स्त्रियामेव स्यात्, पुल्लिङ्गे तस्य प्रयोगः कथमपि न स्यात् इति अत्र एकः प्रश्नः उत्थितः। तद्विषये कथयति कथं पुनः तस्यामेव अप्रतिष्ठमानायां पृष्ठशब्दो वर्तते यथैव हि असौ अकुर्वति किञ्चित् पापं भर्तिकृतान् बधबन्धनादिक्लेशान् लभते पृष्ठशब्दमपि लभते। यथा पञ्चभिर्हलैः कृषति इति प्रतिविधानात् अत्र कर्तृत्वं भवति, एवं स्त्रियापि प्रस्थानादौ कर्तृत्वम् अत्र स्यादेव। साक्षात् तस्याः क्रियायाः अकरणात् अकर्तृत्वं तत्र मन्यते। एवं साक्षात् पापम् अकुर्वत्यपि संविधातृत्वात् कर्तृत्वं तस्य भवत्येव इति आशयः।
यथा एवं कश्चन प्रयोग वर्तते स्वामी दासौ पचता इति। तो स्वामिनः अत्र किमस्ति संविधातृत्वं वर्तते, तो संविधातृत्वात् पक्तृत्वं वर्तते, अर्थात स्वामी तत्र आदिशति तत्र दासं तम ओदनादिकं पच इति। एवं रूपेण तत्र संविधातृत्वेन अत्र स्वामिनः अपि पक्तृत्वं वर्तते, किन्तु यः सेवकः दासः तस्य तु साक्षात् पक्तृत्वं वर्तते, अतएव अत्रापि स्त्रीपुंसयोः प्रस्थातृत्वं तथैव अत्र भवितुमर्हेत। अग्रे तत्र वार्तिकं भवति सुवन्त समास वचनात् चकारान्तानुपपत्तिः। सुवंत समास वचनात् चकारांतता न उत्पद्यते। कथम सुवंतानाम समास तत्र अंतरंगत्वाट्टा सुवंतानाम समास भवति। सुवंतानाम यतो यत्र यह विग्रह भवति तथैव स्यात्। यथा अत्र सुवंतम सुवंतेन सह समस्यते, यथा सुवंतानाम समास इति तत्र वक्तुं वर्तते। सह सुपा इत्यत्र सुसुपा इत्यनुवर्तते सर्वत्र समास विधायक सूत्रेषु, अतः सुवंतम सुवंतेन सह समस्यते एवं रूपेण सर्वत्र जायते। तेन सुवंतानाम समास वचनम समास वचनात् चकारान्तानुपपत्ति, सुवंतानाम चकारान्तता नोत्पद्यते। कथम सुवंतानाम समास तत्र अंतरंगत्वा तत्र टाप स्यात्, तो टाप इसति यत्र अकारान्तता न भवतु मरति। टाप युत्पन्ने समास टाप टाप इसति अनन्तरं समास भवति। स्था शब्द समस्येत, स्था शब्देनापि तत्र समास भवति। तत्र पुंयोगादाख्यायाम् अकारान्तत्वात् इति ई अकारान्तत्वात् इति इकारः न प्राप्नोति, अकारान्तत्वात् तत्र इकारः अर्थात नी प्रत्यय अत्र न भवतु अर्हति। उच्यते तत्र एतस्य समाधानम् सिद्धं तु स्त्रियः पुंशब्देन अभिधानात्, अर्थात स्त्रियः पुंशब्देन अभिधानात् सिद्धं भवति। सिद्धम् एतत् कथं सिद्धं भवति, स्त्रियः पुंशब्देन अभिधानात्, स्त्रियः पुंश पुरुषवाचि शब्देन भी अभिधानं भवति। स्त्री पुंशब्देन अकार आकारान्तेन अभिधीयते, यदो स्त्री अर्थः पुं शब्देन पुंवाचकेन शब्देन या पुल्लिंगेन शब्देन आकारान्तेन अभिधीयते, आकारान्तत्वेन तस्य अभिधानं कथनं भवति। नं श्रोतं पुंयोगादाख्यायां तद्धित लुक् वचनम् इति, अर्थात् अत्र तद्धित पुंयोगादाख्यायां तद्धित लुक् भवति, अतः अत्र तादृशं वचनं वर्तते। उच्यते नैष दोषः आचार्य प्रवृत्तिर ज्ञायति नातः स्थितोत्पत्तिर भवति यदम पुंयोगादाख्यायम् ईकारम शास्ति, अर्थात तत्र तद्युत्पत्तिर भवति यत् पुंयोगादाख्यायम् अत्र ईकारम नाम ङीष् प्रत्ययस्य विधानं वदति, अनेन ज्ञायते अत्र तद्युत्पत्तिर भवति। एतद् विषये उच्यते नैकतस्ति ज्ञापकम्, एवं भूतं ज्ञापकम् एतस्य न भवितुम् अर्हति। कथम ज्ञापकं तदैव तस्य व्यर्थता भवेत्। अस्ति हि एतत् अस्ति हि अन्यत् एतस्य वचने प्रयोजनम्, एतस्य वचनस्य एतस्य वचने अन्यत् प्रयोजनं वर्तते। ये अनीकाराः तद्धिताः तदर्थम् एतस्य, अर्थात् ये ईकारान्ताः तद्धि शब्दाः न सन्ति तत्र एतस्य आवश्यकता वर्तते। कुत्र यथा वृद्धाच्छ इति भवति, अत्र भानोः अयम् भानो इमे भानवीया, अत्र भानु शब्दा तत्र छ प्रत्यय ई इति गुणे गुणे अवादेशे कृते भानवीय इति रूप भवति, स्त्रीपुरुष भानवीय इति भवति। अत्र किमस्ति, अत्र टाप वानार्थ बाधनार्थम इदं वचनं जातम्, यदा टाप उत्पत्ति स्यात् टापस्य यत्र तथा स्वरूपं न भवेत् इति कृत्वा तादृशं समाधानम् अत्र दत्तं वर्तते। एवं ये अनीकारा तद्धिता तदर्थम एतस्य तदर्थम एतस्य आवश्यकता वर्तते। तत्र अग्रे पुनः समाधानं भवति यत् तर्हि आख्या ग्रहणं करोति नहि तद्धितान्तम् आख्या भवति। अत्र आख्या ग्रहण के पुंयोग
योगाद आख्यायाम मित्र आख्या ग्रहण क्रियते तद्धितांतम आख्यान भवते धांतम से आख्यान बजायते अति उच्यते तद्धितांतस्य शब्दस्य प्रकृत्यर्थे पुंसि अवर्तमानात् तत्र तद्धितांतम आख्यान भवतस्य तदेतत् आख्या ग्रहणम तस्येदम इति भेद व्यक्षायामपि तद्धितोत्पत्ति विना पृष्ठ शब्द से स्त्रियां वृत्तित्वम साधुत्वम च ज्ञापयति अर्थात तत्र प्रत्याभूत पृष्ठादि शब्देभ्यः तस्य च लुकि सति तेन प्रत्ययान्तस्य अर्थात तस्य अर्थस्य संप्राप्ति तत्र जायते एव रूपेण एतत् समाधानं दत्तं वर्तते अग्रे तादृशः विचारः भवति अथवा पुनरसु तस्येदम् इत्यनेन अभिसंबंधेन अथवा पृष्ठादि शब्देषु तस्येदम् इति सूत्रेण अत्र अणप्रत्ययः भवति अणप्रत्यय कृते सति अत्र ङीपिशति ङीषिषति अत्र प्राष्ठी इति रूपं जायते अत्र पुनः तं प्रश्नं स्मारयति ननु चोक्तं पुंयोगादाख्यं तद्धित लुग्वचनम् योगाध्याम तत्र तद्धितः लुक् भवति उच्यते न एष दोषा यत्र एष दोषा नास्ति न अवश्यम अवश्यम अयमेव अभिसंबंध भवति तत्र अयमेव संबंध भवति इति अवश्यम नास्ति तस्येदमिति अयमपि एव संबंध भवति सोयमिति सोयमिति यत्र तत्र संबंध भवति प्रश्न भवति कथं पुनः अतस्मिन् सः इत्येतद् भवति वयम् तत्र तद्रूपेण न स्मः तर्हि अत्र कथम् अवश्यमेव अयमेव अभिसम्बन्धः भवति तस्येदमिति अयमपि अभिसम्बन्धः भवति सः अयम् इत्यपि सम्बन्धः भवति अग्रे तावत् उच्यते नैष दोषः नावश्यमेव सम्बन्धः भवति तस्येदमिति अयमपि सम्बन्धः भवति सोऽयमिति कथं पुनः अतस्मिन् सः इत्येतद् भवति अर्थात् यद् वस्तु नास्ति तद्भिन्ने वस्तु अयमिति निर्देशः कथं भवितुम् अर्हति कथं पुनः अतस्मिन् सः इत्येतद् भवति अतस्मिन् सः इति निर्देशः कथं जायते तदा एतस्मिन् विषये भाष्यकारः कथयति तत्र लक्षणया तादृशं स्वरूपं गच्छति चतुर्भि प्रकारैः तस्मिन् सः इत्येतद् भवति चतुर्भि प्रकारैः तत्र सः इति प्रयोगः अतस्मिन् सः इत्येतत् प्रयोगः भवति यथा तादस्थ्यात् तत्र स्थिताः जनाः तद् शब्देन कथ्यन्ते तादस्थ्यात् इत्यस्य उदाहरणं भवति मञ्चाः सन्ति गिरिर्दह्यते अत्र मञ्चाः हसितुं नार्ह मञ्चाः तत्र हसितुं नार्हन्ति तेन अत्र तादस्थ्यात् तत्र मञ्च शब्दस्य मञ्चस्थेषु तादृशं तत्र शक्तिः परिकल्पते तेन मञ्चाः सन्ति इति मञ्चस्थाः सन्ति इति रूपं जायते एवं गिरिर्दह्यते कश्चन एवं भूतः शब्दः यः गिरि तत्र एवमेव सः तत्र तादस्थ्यात् तत्र गिरि इत्यस्य गिरि इति गिरि इत्यत्र गिरिः दह्यते अर्थात् गिरिः न केवलं गिरिते गिरिस्थाः ये तत्र वृक्षादयः ते दह्यन्ते एवं रूपेण तत्र भवति एवं ताद्धर्म्यात् जटिनं यान्तं ब्रह्मदत्त इत्यः अत्र जटिनं यान्तं ब्रह्मदत्त इत्यः इत्युक्तं वर्तते एवं रूपेण एतेषां तादृशं स्वरूपं भवति ये इत्थम् आचारयन्ति अत्र अग्रे तावत् विचारः भवति एतस्य समाधानं किं स्यात् तत्रोच्यते तत्र यस्मिन् मञ्चे एते स्थिताः सन्ति माणवकादयः तत्र तादस्थ्यात् तत्र आवश्यकत्वाच्च अत्र किं जायते लक्षणं भवति तादृशं तेन मञ्चस्थेषु मञ्च इति निर्देशः जायते एवं ताद्धर्म्यात् इत्यपि भवति
एतज्जटिनम यान्तम ब्रह्मदत्त इत्याह। ब्रह्मदत्ते यानि कार्याणि जटिन्यपि तानि क्रियन्ते इत्यतः जटी ब्रह्मदत्तः इति तत्र प्रयोगः भवति इति उदाहरणं जायते। तद्धर्मयति तद्धर्म धारयति इति कृत्वा तद्धर्मारूपः भवति एवं तत्सामीप्यात् यथा गंगायां घोषः कूपे गर्गकुलम् कूपस्य अतीव समीपे गर्गकुलम् भवति तर्हि कूपे गर्गकुलम् इत्युच्यते। एवं गंगाया अत्यंत समीपे यदा घोषा भवति तर्हि गंगायां घोषा गंगा तीरे घोषा इति व्यवहारः न भवति। एवं तत्सामीप्यात् तत्र एवं तत्साहचर्यात् कुन्तान् प्रवेश इत्युक्ते यष्टिः प्रवेश इत्युक्ते ये कुन्तधारिणः सन्ति ये पृष्ठधारिणः सन्ति तेषामेव अत्र एवं रूपेण अत्र गंगायां घोषा इत्यत्रापि सामीप्यात् तत्र तटे आरोपे गंगात्वारोपे सति गंगायां घोषा इति प्रयोगः भवति। कूप समीपे एव तत्र तस्य आरोपतात् कूपे गर्गकुलम् इति भवति। तो एवं रूपेण अत्र विचारः जायते। अत एव अत्र तत्साहचर्यात् यतो हि ये सैनिकाः ते शकुन्तकाः एव सन्ति इति कृत्वा कुन्तान् प्रवेश इत्युच्यमाने ये कुन्तधारिणः सन्ति सहचार्या तेषामेव अत्र प्रवेशः भवति। एवं यष्टिः प्रवेश इत्यापि यः ये यष्टिधारिणः सन्ति तेषां प्रवेशः जायते। तो एवम् अत्र तादृशः विचारः अत्र कृतः वर्तते। अग्रे तावत् अत्र विचारः प्रवर्तते। एतस्मिन् विषये अत्र तत्र भाष्यकारः कथयति अथवा पुनरस्तस्यामेव पृष्ठशब्दः तस्यां नाम स्त्रियामेव तत्र पृष्ठशब्दः सर्वदा प्रयुक्तः भवति पूर्व तत्र पुल्लिङ्गे न भवति। ननु चोक्तं सुबन्तसमासवचनाच्चकारान्तानुचकारान्ततानुपपत्तिः अत्र सुबन्त करणात् समास कथनात् वचन कथनात् तत्र किं स्यात्। एवम् अत्र तस्यां पृष्ठशब्दः सुबन्त समासवचनं च अकारान्ततानुत्पत्ति स्यात् इति विषये अत्र उच्यते नैष दोषः गतिकारकोपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति अत्र एषा परिभाषा भवति। गतिकारकोपदानां कृद्भिः समासः भवति एषा परिभाषा अत्र कृत्या भवति। ये तत्र एवं भूताः शब्दाः तत्र गतिसंज्ञकोपपदकाः अथवा कारकोपपदकाः सन्ति तेषां कृद्भिः कृदं तेन शब्देन सह एवं रूपेण अत्र एतस्य विचारः जायते। गतिकारकोपपदभिः समासवचनम् इति एषा परिभाषा अत्र कर्तव्य तेन न कश्चन दोषः। कानि पुनः अस्याः परिभाषायाः प्रयोजनानि यतोहि केवलम् एकस्यै प्रयोगस्य कृते काचित् परिभाषा नाङ्गीक्रियते तस्य अनेकानि यदा प्रयोजनानि भवन्ति तदा सर्वेषां तत्र प्रयोगाणां सम्पादनाय तादृशी इच्छा भवति। अतः अत्र यः अत्र परिभाषा विशेषः दत्ता गतिकारकोपपदभिः सह समासवचनं तस्य विषये भाष्यकारः कथयति गतिकारकोपपदभिः सह समासः भवति इत्येषा परिभाषा कर्तव्या। कानि पुनः अस्याः परिभाषायाः प्रयोजनानि इति विषये यः प्रश्नः सञ्जातः तस्य प्रश्नस्य विषये अत्र वार्तिककारः वार्तिकं कथयति प्रयोजनमुक्तादल्पाख्यायाम् अत्र प्रयोजनं भवति। कः प्रयोजनः भवति अत्र अव्रविलिप्ति सूपविलिप्ति इति शब्दः वर्तते। अत्र तप्रत्ययान्तः शब्दः वर्तते अभ्रविलिप्त इति सूपविलिप्त इति सुबन्तानां समासः तत्र अन्तर्गत्वा तत्र टाप् जायते। टाप् इत्युपन्ये अत्र समासः विधि लिप्ता शब्द समासे नैव एवं
उच्यते कान गुना से परिभाषा प्रयोजनम तादाल्पाख्यायम अत्र प्रयोजनम अस्ति अब्र विलिप्ति सूप विलिप्ति इति प्रयोग वर्तते सुमंता नाम समासा तत्र अंतरंगत्वा टाप टाप उत्पन्ने समासा अंतरंगत्वा पूर्व टाप भवति टाप उत्पन्ने सति अनंतरम समासा भवति विलिप्त शब्द समस्येत विलिप्त तत्र संभवति तदल्पाख्याय अकारांतादिति ङीष् न प्राप्नोति अत्र अकारांतात् अत्र ङीष् न भविष्यति अतः टाप इव स्यात् अत्र एवम् एतस्य व्याख्यानं संजातम् अग्रे तावत् भाष्यकारः कथयति जातेर्ङीष् विधाने प्रयोजनं व्याघ्री गच्छति व्याघ्रत्व जात विशिष्टा स्त्री व्याघ्री एवमेव तत्र कृपणत्व एवम् अत्र कश्चन दोषः कथितः वर्तते अग्रे तावत् द्वितीयं वार्तिकं भवति स्तो काल्पकृच्छ एवम् अत्र किमुच्यते तो अत्र उच्यते यत् अत्र जातेरंगीष विधाने प्रयोजनम व्याघ्री कच्छपि सुबंता नाम समास तत्र अंतरंगत्वा टाप उत्पन्ने समासा ग्रह शब्दा समस्येत तत्र जातेरंगीष विधाय उपधाति व्यकारांता तत्र ङीष् न प्राप्नोति इति प्रश्न तस्य विषये अत्र भाष्यकार कथयति समासांतस्य णत्वे प्रयोजनं वर्तते कथं प्रातिपदिकान्तस्य णत्वे समासांत ग्रहणम असप्रधानांतम प्रतिषेधयति तात्पर्यं किमस्ति समासांतस्य णत्वे प्राप्ते समासांतस्य यदा णत्वं प्राप्तं भवति तो तत् तस्मिन् विषये कथयति प्रातिपदिकान्तस्य भावे समासांत ग्रहणम असमास प्रतिषेधार्थम् यत् प्रातिपदिकस्य णत्वे तत्र समासांत ग्रहणम असमासांत प्रतिषेधार्थं वर्तते तस्मिन् क्रियमाणे वाशवापिणी व्रीहिवापिणी एते प्रयोगाः तत्र सिद्धा भवन्ति अग्रे तावत् प्रातिपदिकान्तस्य णत्वे समासांत ग्रहणम असमासांत प्रतिषेधार्थम् इति भाष्यकारः वक्ति किं स्यात् अनेन तस्मिन् क्रियमाणे वाशवापिणी व्रीहिवापिणी सुबन्तानां समासा भवति तेन अन्तरङ्गत्वात् नकारान्तत्वात् ङीप् ङीप् उत्पन्ने सति समासः वापरि शब्दः तत्र समासान्तस्य इति णत्वं न अत्र समासान्त सूत्रेण अत्र णत्वस्य तत्र प्रतिषेधः जायते अग्रे तावद् विचारः भवति यत् कृदन्तात् तद्धिते वृद्धिस्वरौ च यदा कृत प्रत्ययान्तात् तद्धित् प्रत्ययः भवति तर्हि किमर्थं भवति वृत्त्यर्थं स्वरार्थं च तत्र अग्रे उच्यते यदि हि अग्रे तावत् उच्यते कृद्ग्रहणे गतिकारकपूर्वस्याप् ग्रहणं भवति अतः संघातात् उत्पत्ति भविष्यति समस्तात् शब्दात् तत्र उत्पत्ति स्यात् तदा उच्यते यदि तर्हि एषा परिभाषा अस्ति नैतदस्या परिभाषाया प्रयोजनं भवति एतयैव सिद्धम् अर्थात् तर्हि एषा परिभाषा अस्ति एषा परिभाषा वर्तते अर्थात् कृतग्रहणे कृतकारपूर्वस्यापि ग्रहणं भवति एषा परिभाषा अत्र सिद्धा भवति न एतदस्याः परिभाषायाः प्रयोजनं भवति एतत् अस्याः परिभाषा प्रयोजनं न भवति इति स्वतन्त्र प्रयोजनं वर्तते एतैव अत्र सिद्धं जायते अनेन परिभाषा तत्र सिद्धं भवति इति उक्तवान् एतस्मिन् विषये भाष्यकारः कथयति किं कथयति यदि तर्हि एषा परिभाषा नैतादृश्याः परिभाषायाः प्रयोजनं भवति एवम् अग्रे तावत् उच्यते अस्तु
न सिद्ध्यति इति प्रयोगः तत्र सिद्धः न स्यात् किं कारणम् अप्रातिपदिकत्वात् तेषां प्रातिपदिकसंज्ञा न स्यात् यदि कृदन्तात् प्रातिपदिकसंज्ञा भविष्यति उच्यते ननु चोक्तम् इदानीं प्रातिपदिकसंज्ञामपि एतया परिभाषया इह शक्यम् उपस्थापितम् अर्थात् प्रातिपदिकसंज्ञा विषयेपि एवं अत्र ननु च एदानीं प्रातिपदिकसंज्ञायामपि अचेतया परिभाषया इह शक्यम् उपस्थापितम् अत्र उपस्थापितुं कथं शक्यम् उच्यते नेत्यः अग्रेपि आतावत् अत्र विचारः भवति कीदृशः विचारः भवति अत्र विचारः भवति यत् अप्रातिपदिकात् प्रातिपदिकसंज्ञा न स्यात् कृदन्तत्वात् प्रातिपदिकसंज्ञा करणीया भवति अतएव अत्र प्रातिपदिकसंज्ञायाम् अपि एतया परिभाषया इह शक्यम् उपस्थातुम् अनया परिभाषा तत्र एतस्य उपस्थानमत्व भवितुम् अर्हति उच्यते नेत्या तथा न भवितुम् अर्हति नै मूलकेन उद्घोषं भुक्ते इति वाक्येऽपि लुक् प्रसज्येत एवमेव उच्यते नेत्यः इह मूलकेनोपदंशं भुङ्क्ते इति वाक्येऽपि लुक् प्रसज्येत तत्रापि लुक् स्यात् उच्यते स्वरे च दोषः स्यात् प्रकारकः प्रकरणम् अत्र गतिकारकोपदात् कृदन्तम् उत्तरपदं प्रकृतिस्वरं भवति तेन सह स्वरः अत्र कथनीयः तो एवं अत्र विचार संजायते अत्र स्वरे दोष भवति प्रकारकः प्रकरणं गतिकारकोपदात् कृदन्तम् उत्तरपदं प्रकृतिस्वरं भवति ईश्वरः अत्र न स्यात् उच्यते नैष दोषः अत्र द्वे अत्र प्रातिसंज्ञे अत्र प्रातिसंज्ञे कौ शब्दौ द्वौ वर्तेते एकः अग्रे तावत् उच्यते नैष दोष अत्र द्वे अत्र प्रातिपदिकसंज्ञे अत्र प्रातिसंज्ञकौ द्वौ शब्दौ वर्तेते अवश्यापि समुदाय समुदाख्यापि अवश्यापि समुदाख्या तत्र भवति तत्र अवयवस्य या प्रातिपदिकसंज्ञा तदाश्रयः स्वरः अत्र फिषोऽन्तोदात्त इति सूत्रे अन्तोदात्त भवितुमर्हति एवं रूपेण अत्र भूयान् विचारः अत्र सञ्जातः अग्रे तावत् वयम् अत्र आगामिनि दिने एतद्विषये चिन्तयामः अद्य अत्र विरम्यते सर्वेभ्यो नमः जय कृष्ण